अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहारराज्याय अभ्यर्पयेत् 13,000,कोटिरूप्यकान्विताः अनेक परियोजनाः। अधिगंगम औटा सिमरिया सेतु परियोजनायाः अपि कुर्यात् उद्घाटनं प्रधानमन्त्री। नूतन रेलयान परिचालनमपि असौ हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तयेत् अद्य। प्रधानमंत्री नरेन्द्र मोदी तावदद्य एव पश्चिमबंगालराज्याय अपि 52,000,कोटिरूप्यकाणां परियोजनादीनाम् उपायनं प्रयच्छेत्। कोलकातानगरे नूतनस्य मेट्रो रेलमार्गत्रयस्य अपि समारम्भं कुर्यादसौ। भाजपा इत्येतस्य दलस्य कार्यकर्तृभिः सममेव प्रधानमन्त्री तत्र मार्गप्रदर्शनं विधाय जनसभामपि सम्बोधयेत्। दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च इत्वराणां कुक्कुराणां सनिग्रहं पर्यवेक्षणकेन्द्राणि यावत् प्रापणस्य सुनिश्चयन प्रकरणे उच्चतमन्यायालयः अद्य प्रख्यापयेत् स्वकं निर्णयम्। गते आदेशे परिवर्तनयाचनाम् आलक्ष्य एतस्मिन् प्रकरणे शीर्षन्यायालयेन स्वनिर्णयः सुरक्षितः आसीत् स्थापितः। युद्धस्थितिं समापयितुं संघर्षसमापनपरं संवादविशेषं प्रति समुद्यतः इस्राएलदेशः। बेंजामिन नेतन्याहू इत्येतेन उद्घुष्टं बन्धकानां मोचनमपि भविष्यति अत्र सर्वथा सुनिश्चितम्। अथ कजाखस्तानदेशे आयोज्यमानायाम् एशिया महाद्वीपीय लक्ष्यवेध प्रतियोगितायां भारतीयलक्ष्यवेधकानाम् उत्कृष्टं प्रदर्शनम्। एयर राइफल इत्याख्यश्रेण्याः पुरुषवर्गे स्पर्धाक्रमे चीनदेशं पश्चीकृत्य भारतेन विजितं तावत् स्वर्णपदकम्। सम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहारराज्याय 13,000,कोटिरूप्यकान्विताः अनेक परियोजनाः अभ्यर्पयेत्। बिहारराज्यस्य स्वप्रवासक्रमे अधिगंगम औटा सिमरिया सेतु परियोजनायाः अपि उद्घाटनं प्रधानमन्त्री अद्य कुर्यात्। तत्र तावदद्य नूतन रेलयान परिचालनम् अपि असौ हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तयेत् इत्यपि अवधातव्यम्। प्रधानमन्त्री नरेन्द्र मोदी तावत् अद्य एव पश्चिमबंगालराज्याय अपि 52,000,कोटिरूप्यकाणां परियोजनादीनाम् उपायनं प्रयच्छेत्। तत्र कोलकातानगरे नूतनस्य मेट्रो रेलमार्गत्रयस्य अपि समारम्भम् असौ कुर्यात्। भाजपा इत्येतस्य दलस्य कार्यकर्तृभिः सममेव प्रधानमन्त्री तत्र मार्गप्रदर्शनं विधाय जनसभामपि सम्बोधयेत् इति अवधातव्यम्। लोकसभायाः कार्यजातं ह्यः प्रभृते अनिश्चितकालं यावत् स्थगितं जातमस्ति। तावद्ह्यः अपि विपक्षगतकोलाहलकारणात् लोकसभागतं कार्यजातं बाधितमेव। प्रथमबाधानुगुणं द्विप्रहरं 12 यावत् कार्यजातस्य स्थगनं जातं। ततः यदा कार्यजातारम्भः अभवत् तदा पुनरपि विपक्षोत्पादितकोलाहलवशात् लोकसभायाः अध्यक्षः ओम बिर्ला इत्यसौ लोकसभायाः कार्यजातं अनिश्चितकालं यावत् स्थगितं विहितवान्। तेन तावत् एतदपि सूचितं यदेतस्मिन् हि प्रावृट्सत्रे 14 संख्याकानि प्रशासनपराणि विधेयकानि प्रस्तावितानि, यत्र आहत्य 12 विधेयकानि अभ्युपगतानि अभवन्। सहैव ऑपरेशन सिन्दूर इत्याख्य विशिष्टाभियानविषये अथ भारतस्य अन्तरिक्षकार्यक्रमपराणाम् उपलब्धीनां विषये च विशेषचर्चानुष्ठानम् अभवत् इति। यह सत्र 31 जुलाई 2025 को आरंभ हुआ था। इस सत्र में 14 सरकारी विधेयक पुनर्स्थापित किए गए तथा कुल 12 विधेयक पारित किए गए। दिनांक 28 और 29 जुलाई को ऑपरेशन सिंदूर पर विशेष चर्चा हुई, जिसका समापन माननीय प्रधानमंत्री जी के उत्तर के साथ हुआ। दिनांक 18 अगस्त 2025 को भारत के अंतरिक्ष कार्यक्रम की उपलब्धियों पर विशेष चर्चा प्रारंभ की गई।
लोकसभाध्यक्षः ओम बिरला वर्यः सदन संबद्ध कार्य संपादनावधौ विपक्षोत्पादित कोलाहलमालक्ष्य सभर्त्सनम् अवदत् यत् निरन्तरं कार्यावरोध प्रकृतेः अथा योजनाबद्ध व्यवधानानां च कारणाभ्याम् एतस्मिन् सत्रे वयं कष्टेन 37 मिताः होराः यावदेव कार्यं सम्पादयितुं शक्ताः जाताः। जनप्रतिनिधित्वं हि अस्माकं सम्पूर्णः अपि देशः निरीक्ष्यमाणः। असौ अवदत् यत् लोकसभायां वा संसत्परिसरे वा विरोधोद्घोषणं, लिखितपट्टिका प्रदर्शनं, योजनाबद्धं कार्यावरोधजननं च नूनं संसदः शिष्टाचारमेव अधिकाधिकं विनाशयन्ति इति। इस सत्र में कार्यसूची में 419 तारांकित प्रश्न शामिल किए गए थे, किंतु लगातार नियोजित व्यवधान के कारण केवल 55 प्रश्न ही मौखिक उत्तर दिए जा सके। हम सभी ने सत्र के प्रारंभ में तय किया था कि हम इस सत्र में 120 घंटे चर्चा करेंगे। बिजनेस एडवाइजरी कमेटी में भी इस पर सहमति बनी थी, लेकिन लगातार गतिरोध और नियोजित व्यवधान के कारण हम केवल 37 घंटे ही चर्चा कर पाए। संसदः प्रावृट् सत्रं यतः ह्यः एव समाप्तमभवत् तावत् राज्यसभायाः उपसभापतिः हरिवंशः एतद् अभिलक्ष्य सूचितवान् यदेतस्मिन् सत्रे सदनस्य उत्पादनपरत्वं प्रतिशतं प्रायः 39 मितमेव जातम्। यत्र 41 होराः यावदेव कार्यम् अनुष्ठितम् अभवत्। सदस्यानां समक्षं 85+ प्रश्नेभ्यः एव सर्वथा अवसरः प्राप्तः आसीत्, परन्तु एतेषु केवलाः 14 प्रश्नाः एव जाताः। केन्द्रीय मंत्री किरण रिजिजू इत्यसौ ऐषमः प्रावृट् सत्रस्य अवसाने सति पत्रकारसम्मेलनं विधाय सत्रगत कार्यजात विषये विशिष्य सर्वान् सूचितवान्। विपक्षोत्पादितकोलाहलम् अवलम्ब्य असौ अवदत् यत् संसदः प्रावृट् सत्रे समग्रतः सकलः अपि विपक्षः बाधकः असिध्यत्। तेन निगदितं यत् विपक्षः विधेयकविषये अनुष्ठिते चर्चाक्रमे भागं न गृहीतवान् अथ जनहितपरान् पूर्तिक्रमान् अभिलक्ष्य च सततं बाधामेव उत्पादितवान् इति। संसदीय अभ्यन्तरजालक्रीडा संवर्धन विनियम विधेयकम् अभ्युपगतम् अभवत्। राज्यसभायाम् एतस्य विधेयकस्य अभ्युपगमनम् आधृत्य केन्द्रीय मन्त्री अश्विनी वैष्णवः सर्वेभ्यः सांसदेभ्यः अथ प्रधानमन्त्रिणे नरेन्द्र मोदिने अपि धन्यवादवचांसि व्याहृतवान्। तेन निगदितं यत् अभ्यन्तरजालक्रीडानां माध्यमेन युवजनेषु दुर्व्यसनवृत्तिः वस्तुतः प्रसृता जायते स्म, अतः संसदा तावत् इतः मुक्तिः प्रदीयमाना अस्ति। सहैव ई-स्पोर्ट्स् इत्येतस्य उपक्रमस्य प्रवर्धनमुद्दिश्य अपि केन्द्रीयमन्त्री वैष्णवः मन्तव्यं स्वकं प्रकाशितवान्। दिल्ल्यां राष्ट्रियराजधानीक्षेत्रे च इत्वराणां कुक्कुराणां सनिग्रहं पर्यवेक्षणकेन्द्राणि यावत् प्रापणस्य सुनिश्चयनप्रकरणे उच्चतमन्यायालयः अद्य स्वकं विशिष्टं निर्णयं प्रख्यापयितुं सिद्धः। गते आदेशे परिवर्तनयाचनाम् अभिलक्ष्य एतस्मिन् प्रकरणे शीर्षन्यायालयेन स्वनिर्णयः सुरक्षितः स्थापितः आसीत् इति अवधेयास्पदं तथ्यम्। गगनयानाभियानम् अभिलक्ष्य जातायां पत्रकारवार्तायां केन्द्रीयमन्त्री जितेन्द्र सिंहः संसूचितवान् यत् 40-2000 यावत् भारतं चन्द्रमसि अवतरणं कुर्यात्। अन्तरिक्षक्षेत्रे भारतस्य विशिष्टं साफल्यमेतत् भविष्यति। एतेन सहैव असौ उक्तवान् यत् अन्तरिक्षक्षेत्रे प्रगतिदृशा प्रवर्तमानः 25-2000 वर्षः अत्यन्तम् अनुकूलः इति। भारतीय अंतरिक्षानुसंधानसंघटनस्य अध्यक्षः तावदुक्तवान् यत् गगनयानाभियानं प्रविधिदृशा समाह्वानयुतमस्ति। एतावता प्रतिशतं 80 मितानि परीक्षणानि पूर्णानि अपि जातानि। अवशिष्टः च परीक्षणभागः 26-2000 वर्षस्य मार्चमासात् पूर्वं सम्पन्नः भवेत्। एतदर्थं प्रयत्नाः विधीयमानाः सन्ति।
एक्सिओम 4 इत्याख्ये विशिष्टाभियाने शुभांशुशुक्लः उक्तवान् यत् सप्ताहद्वयं यावत् अन्ताराष्ट्रियान्तरिक्षकेन्द्रे अस्माभिः अनेकानि प्रशिक्षणानि विहितानि। असौ उक्तवान् मानवान्तरिक्षाभियानसम्बद्धानि प्रशिक्षणानि अत्यन्तम् उपयोगाय कल्पन्ते इति। वाराणसी स्थितस्य काशी हिंदू विश्वविद्यालयस्य मालवीय मूल्यानुशीलन केन्द्रस्थिते महामना इत्याख्ये सभागृहे नागकूपशास्त्रार्थ समित्या विद्वत् सम्मान समारोहः समायोजितः। एतस्मिन् सम्मान समारोहे देशस्य 12 संख्याकानां विशिष्ट विदुषां सम्माननम् अभवत्। कार्यक्रमे मुख्यातिथिरूपेण समागतेन असमराज्यस्य राज्यपालेन लक्ष्मणाचार्यवर्येण एतेषां विदुषां पारम्परिकरीत्या सम्माननं कृतम्। एते विद्वांसः सन्ति स्वस्वक्षेत्रे नामधन्याः, शास्त्रसंरक्षणपराः, भारतीयज्ञानपरम्परापोषकाः, संस्कृतसेविनः च आचार्याः दिनेश कामतः, सुकांत सेनापतिः, राजाराम शुक्लः, लक्ष्मीनिवास पाण्डेयः, श्रीकिशोर मिश्रः, शिवशंकर मिश्रः, रमाकांत पाण्डेयः, धर्मदत्त चतुर्वेदी, भारत भूषण त्रिपाठी, रामसलाहि द्विवेदी, कौशलेन्द्र पाण्डेयः, एस महादेव घनपाठी च। एतस्मिन् अवसरे मुख्यातिथिः असम राज्यपालः लक्ष्मणाचार्यः सम्बोधनक्रमे काश्याः शास्त्रार्थपरम्परां भृशं प्रशस्तवान्। असौ उक्तवान् यत् काशी विद्वद्भिः एषा परम्परा संरक्ष्यमाणा अस्ति। अवधानयोग्यं यत् एतस्मिन् अवसरे काश्याः अथ देशस्य उद्भटाः विद्वांसः अपि तत्र समुपस्थिताः दृष्टाः। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।